ये भवतां श्रीकण्ठभाष्यं वर्तते, ग्रन्थः भवतां पुरतः। इदानीं न वर्तते स्वामीचरण। अच्छा, वैनमेव अध्येष्यामः। जी इदानीं यदि ये भाष्यं नास्ति तर्हि ग्रन्थं विना जी केवलं जी श्रवणेनैव अस्य सम्यक् ये न लगति, अर्थः न लगति, तो पौर्वापर्य जी अनुसन्धानाय ग्रन्थः अपेक्षते। जी स्वामी। इदानीं भवान् आगतः, दिल्लिकायाम् आगतः यद्वा स्वग्रामे स्थितः? अहं दिल्ल्याम् अस्मि स्वामीचरण। तो ये आरब्धं किं भवतां संस्थानं? संस्थाने कक्षा न चलति, आन्लैन् परन्तु भवति? इंटरनेट माध्यमेन। अच्छा, जी परश्वः सूर्यग्रहणं वर्तते, भारतवर्षे दृश्यम् अस्ति न वा? भारतवर्षे नास्ति। तर्हि तु सूतकमपि न भविष्यति। हाँ, ग्रहण ग्रहणं यदि दृश्यं न भवति तदा सूतकम् अपि तस्य न भवति। ॐ विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिर्बोधभूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये।
ये योग तंत्रागम परानंद मंडली इत्यस्मिन् जी एक मालिनी व्यय वार्तिक नामधेय ग्रंथः मया अपलोड कृतम् जी प्राप्तम् अन्विष्यताम् अ, जी किञ्चित् प्राप्तम् अस्यापि परिशीलनं क्रियते। जी भवतां संस्थाने तु योगतन्त्रागमः इत्यस्य कक्षा न चलति, चलति वा? कस्य कक्षा? ये योगतंत्रागम
पाठ्यक्रमः न चलति, आचार्यः शास्त्री न वा? अत्र न चलति। ये सम्पूर्णानन्द इत्यस्य पाठ्यक्रमं तत्र अस्ति। अधिकृत्य अस्माभिः क्रियते। ये मालिनी विजय वार्तिकं जी त्रिकशास्त्रस्य त्रिकशास्त्र शैवाद्वैत इत्यस्य ग्रन्थः वर्तते। जी ये अपि अध्येयम् अस्माभिः। जी किन्तु बहु दीर्घं यावत् चलिष्यति, चतुस्सूत्री। इदानीं तु एकसूत्री अपि नाभवत्। जी जी। ॐ श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं वटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान् द्व्यश्चतुष्कषष्टिनवकं वीरावली पंचकं श्रीमन्मालिनी मंत्रराजसहितं वन्दे गुरुर्मण्डलम्। विमलकलाश्रयाभिनवसृष्टिमहाजननी भरिततनुश्च पञ्चमुखगुप्तरुचिरजनकः तदुभययामलस्फुरितभावविसर्गमयं हृदयमनुत्तरामृतकुलं मम संस्फुरतात्। वनेन विमलकलाश्रयाभिनवसृष्टिमहाजननी इत्यस्य विस्तीर्णं व्याख्यानम् अस्माभिः परात्रिशिकायाध्ययनावसरे अधिगतम्। जी अत्र स्वपितुः मातुश्च स्तवन स्मरणं विषयेण माहेश्वराभिनवगुप्तः स्वयं आत्मनः अभिनवसृष्टिमहाजननी भरिततनुः पञ्चमुखगुप्त इत्यादिभिः तत्र शिवयोः सामरस्येन यामलेन जी जी मम अहम् अध्यात्मपक्षे अहं शिवयोः यामलेन उत्पन्नः, लौकिकपक्षे विमलकलाश अभिनव तस्य अभिनवगुप्तस्य माता विमलकला और पंचमुखगुप्तः जनकः। जी एवं अस्य अर्थान्तर ऊहे उभयोः अपि प्रशस्तिः क्रियते अनेन। यदि अबोधकिरणैरुल्लसद्भिः समन्ततः विकासित हृदयाम्बुजा वयं स जगत जयतात् गुरुः। स गुरुः अस्य गुरुः अस्य जी गुरुः उत्पलदेवाचार्यः। यदि बोधकिरणैरुल्लसद्भिः समन्ततः स आसमन्तात् यस्य बोधकिरणैः ज्ञानरश्मीनां प्रसारेण हृदयां वयं विकसितहृदयाम्बुजाः स अस्माकं गुरुः जयतात्। जी साभिमर्श अच्छा पठ्यताम्। साभिमर्श तृतीयः श्लोकः। जी साभिमर्श षडर्धार्थ अस्मिन् यन्त्रे मया अच्छा तत् सम्यक् ग्रन्थस्य सम्यक् न डाउनलोड आयाति। न शक्यते। अच्छा चलो इतः जी जी श्राव्यते। साभिमर्श जी षडर्धार्थ पंचस्रोतः समुज्ज्वलात् यः प्रादात् मह्यमर्थौघान् दारुगत्यदलनव्रतान्। तो ये साभिमर्श षडर्धार्थः त्रिकस्य अर्थः पंचस्रोतः समुज्ज्वलान् पंचाम्नायेभ्यः यद्वा भगवतः परमेश्वरस्य पंचमुखेभ्यः यत् षडर्थं विनिसृतं यः जी प्रादात् मह्यमर्थौघान् दौर्गत्यदलनव्रतान्। दौर्गतिः दुर्गतिः तत् किं दुर्गतिर्भवति तिर्यगादि स्थावरान्तेषु यत् दुर्गतिर्भवति तस्य जी दलनव्रतान् अर्थौघान् मां प्रादात् यः इति जयतात् गुरुः इत्येनं संबध्नाति। जी श्रीमत् सुमति संशुद्ध सद्भक्त जनदक्षिणः शंभुनाथः प्रसन्नो मे भूयात् वाक्पुष्पतोषितः। शंभुनाथः अपि येषां गुरुः आसीत्। शंभुनाथः गुरुः। श्रीमत् सुमति संशुद्ध सद्भक्त जनदक्षिणः एवं शंभुनाथः प्रसन्नो मे
भूयाद वाक्पुष्पतोषितः। वाक्पुष्पतोषितः स्तुत्यादिभिः प्रसन्नः जी शंभुनाथः मे प्रसन्नः भूयात्। गुरुभ्योऽपि गरीयांसं युक्तं श्रीचुखलाविदं वन्दे यत्कृतसंस्कारस्थितोऽस्मि गलितग्रहः। चुखला मन्यस्य पितुः पर्यायः आसीत्, पिता। जी यत्कृतसंस्कारस्थितोऽस्मि गलितग्रहः, येन संस्कृतः अहं गलितग्रह ग्रह पाशादिभ्यः विनिर्मुक्तः स्थितोऽस्मि। स गुरुभ्योऽपि गरीयांसं युक्तं योगिनं चुकुल इति नामधेयं वन्दे। ततो गुरुतरः श्रीमान् भूतिराजो महामतिः जयताद् भक्तजनता समुद्धरणसाहसः। स्पष्टं। श्री सोमानंद संबोध श्रीमद उत्पल निसृता जयंती संवेदामोद संदर्भा दिक्प्रसर्विणः। आन सोमानंद येषां ग्रन्थाः शिवदृष्टि अस्माभिः अधीतं। सोमानंद पादस्य प्रबोधितेन श्रीमदुत्पल निःसृताः श्रीमदुत्पलदेवाचार्यस्य मुखात् विनिसृताः संविदामोद संदर्भः दिक्प्रसर्पिणः दिक्षु प्रसरणशीलाः संविदामोद संदर्भाः जयन्ति। तद्दृष्टि संस्कृतिच्छेदी प्रत्यभिज्ञोपदेशिनः श्रीमल्लक्ष्मणगुप्तस्य गुरोर्विजयते वचः। तो तद्दृष्टि संस्कृतिच्छेदी, तद्दृष्टि ही ये सोमानंद उत्पल देवाचार्य से दृष्टिया तद्दर्शनेन ये संस्कृति ही छिद्यते अनेन तादृश्या तादृशेन प्रत्यभिज्ञायाः उपदेशिनः श्रीमत् लक्ष्मणगुप्तस्य गुरोः वचः विजयते वचांसि जीयन्ते इति अष्टमः। अप्यसंख्यनवास्वाद चमत्कारैक दुर्मदा येनानुत्तर संभोग तृप्ता मे मति षट्पदी। असंख्य नवास्वाद चमत्कारैक दुर्मदा येन अनुत्तर कीदृशः वचः विजयते। असंख्य नवस्वाद नवरसादि व्यपेक्षया चमत्कारैः आत्मविश्रान्तिः यद्वा आनंद अत्र विमर्श एव चमत्कृतिः। चमत्कारैक दुर्मदा येन अनुत्तर संभोग तृप्ता मे मति षट्पदी। येन अनुत्तर संभोगः अनुत्तरः भवति। यत् अनुत्तर अस्माभिः अधीतम् अनुत्तरं कथं देव सद्य कौलिकसिद्धिदम् इति परात्रिशिकायां। तस्य संभोगेन संतृप्ता मे मति षट्पदी। षट्पदी भ्रमरी मम बुद्धिरूपिणी षट्पदी येन अनुत्तरेण संयुक्ताः तृप्तिं प्राप्ता। यदेकमयतामाप्य स्वात्मन्येव तथा स्थिता तदस्याः प्रोषितोन्मिषन्त्येव विविधानाद संपदः। तो तद नाम एतावता गुरोर्विजयते वचः इत्येव तस्यैव उपब्रह्मणं क्रियते। तद एकमयतां प्राप्य स्वात्मन्येव तथा स्थिता तदस्याः प्रोन्मिषन्त्येव विविधानाद संपदः। तत् एकतां प्राप्तः एकघनाता स्वात्मन्येव तथा स्थिताः तदस्याः प्रोन्मिषन्त्येव विविधानाद संपदः। तत्र नवविधः नादः भवति, मतान्तरे अष्टविधः भवति भर्तृहरि इत्यादीनां मते। तो तादृशः नादसम्पदः प्रोन्मिषन्ति विकसन्ति। सत्शिष्यकर्णमन्द्राभ्याम् अर्थितोऽहं पुनः पुनः वाक्यार्थं कथये श्रीमन् मालिन्यां यत् क्वचित्। तो अत्र ग्रन्थो यस्य प्रवृत्तिनिमित्तिः यद् अनुबन्धः ग्रन्थस्य प्रस्तूयते। सत्शिष्यकर्णमन्द्राभ्यां सत्शिष्याणां वारं मन्द्राभ्याम् अहं पुनः पुनः प्रार्थितः
अतएव मालिन्याः मालिनीतन्त्रस्य यत् क्वचित् क्वचित् वाक्यार्थं कथये तस्यैव नाम मालिनी विजयवार्तिकम्। औचित्येन इतरत्यागात् वाच्यवाचकयोर्मिथः वर्तनावर्त एतस्मिन् साधुशास्त्रं च वार्ति। इदानीं वार्तिकं किं नाम वार्तिकं तत् परिभाष्यते। औचित्येन इतरत्यागाद् वाच्यवाचकयोर्मिथः, वाच्यवाचकयोः इतरत्याग औचित्येन वर्तनावर्त एतस्मिन् साधुशास्त्रं च वार्तिकम्। मिथः वर्तनावर्तः एतस्मिन् साधुशास्त्रं वार्तिकम् इति नामधेयः कथ्यते। ये हर्निशं प्रकाशन्ते सर्वस्य च न गोचरे नुमोऽभिनवगुप्तांस्तान् शिवचन्द्रांशु सञ्चयान्। अत्र ये मन्ये प्रक्षिप्तं वर्तते यतोहि अस्य वार्तिककारेण अन्येन प्रणीतं। ये अहर्निशं प्रकाशन्ते सर्वस्य च न गोचरे, स्वयं अन्यान् प्रकाशन्ते। स्वपरावभासनक्षमः शब्दार्थवत् तत्र नास्ति। सर्वस्य च न गोचरे, तत्र मातृका आदिव्यपेक्षया अज्ञातार्थे यत् कन् प्रत्ययः भवति मातृकायां, स्वतः मातृका दीक्षितानां कृते अगोचरा भवन्ति। मातृकाभिः सर्वम् अन्यत् सर्वं प्रकाश्यते। तो अभिनवगुप्तांस्तान् शिवचन्द्रांशु सञ्चयान्, अभिनवगुप्तान् शिवचन्द्रांशु सञ्चयान् तान् नुमः। स्पष्टम्? जी जी स्वामी। जयन्ति जगतानंद विपक्षक्षपण क्षमा परमेश्वर मुखोद्भूत ज्ञान चंद्र मरीचयः। परमेश्वरस्य मुखात् विनिसृताः जगदानन्दस्य ये विपक्षिणः सन्ति, ते ये क्षपणः, तेषां क्षपणे अलं समर्थाः मरीचयः रश्मय ज्ञानचन्द्रमरीचयः, ज्ञानचन्द्रस्य मरीचयः रश्मयः जयन्ति। स्पष्टम्? जी स्वामी चरण। अनियंत्रित सद्भावाद् भावाभेदैकभागिनः यत्प्राग्जातं महाज्ञानं तदरश्मिभरभैरवं ततः तादृक्स्वमायीय हेयोपादेयवर्जितं वितती भावनाचित्र रश्मितामात्रभेदितम् अभिमर्शस्वभावं तत् हृदयं परमेशतुः तत्रापि शक्त्या सततं स्वात्ममय्या महेश्वरः। वो अत्र अनियंत्रित सद्भावात् भावाभेदैक भाव अनियंत्रित सद्भाव अभावात् भेदैक भागिनः यत्प्राग्ज्ञातं महाज्ञानं तदरश्मिभरभैरवम् ततस्तत्तादृक् मायीय हेयोपादेय वर्जितं वितती भावनाचित्र रश्मितामात्र भेदितम् अभिमर्श स्वभावं तद हृदयं परमेशितुः। परमेशितुः कीदृशस्य परमेशितुः? अनियंत्रित सद्भावात् भावा अनियंत्रित सद्भाव अनियंत्रित स्वातंत्र्यं स्वातंत्र्यात् स्वातंत्र्य सद्भावात् भावाभेदैकभागिनः। यः भैरवः अभेदैकभागिनः ये अत्र भागिनः यत् प्राग्जातं महाज्ञानं, यत् महाज्ञानं पुरा उत्पन्नं तदरश्मिभरभैरवं, तज्ज्ञानस्य रश्मेः रश्मिवान् रश्मिं भरति व्याप्नोति तादृशं भैरवं ततस्तादृक् स्वमायीय हेयोपादेयवर्जितं वितती भावनाचित्र रश्मिता मात्र भेदितम्। अतः तादृक् स्वमायीय हेयोपादेयवर्जितं। हेयोपादेय कल्पना मायया एव, भैरवस्य मायया एव भवति। तो ततः तादृक् स्वमायीय हेयोपादेय वर्जितं वितति भावना चित्रं। विततं यदि वितते व्याप्ते यत् भावना रश्मिता मात्र भेदे, तत्र भेदः कुतस्मात् आयातः? भावनया वितति भावना चित्र रश्मिता मात्र भेदितम् अभिमर्श स्वभावं तद हृदयं परमेशितुः। ये परमेश्वरस्य अभिमर्श स्वभावं यद् हृदयं वर्तते तत्रापि शक्त्या सततं स्वात्ममय्या महेश्वरः सदा संघट्टमासाद्य समापत्तिं परां व्रजेत्। परमेश्वरः तत्रापि तद् हृदये
हृदयं परमेषु तु हृदयं शक्तिरेव तावत्। तत्रापि सततं स्वात्ममय्या शक्त्या महेश्वरः संघट्टमासाद्य एकतां प्राप्य समापत्तिं व्रजति। जी समापत्तिः विश्रांतिं प्राप्नोति। तदास्य परमं वक्त्रं विसर्ग प्रसरास्पदम् अनुत्तर विकासोद्यत जगदानंद सुंदरम भावि वक्त्र विभावेन बीजं सर्वस्य यत्सितं हृदस्पंद दृक्परासार निर्णामि ऊर्म्यादितन्मतम् एतत्परं त्रिकं पूर्वं सूक्ष्मम् इति पाठः सर्वशक्य विभागवत्। तो तस्य पंचमे महिम्नि विश्रान्तः यदानीं स्वमायया संघट्टमासद्य परां समापत्तिं व्रजति तदास्य परमं वक्त्रं विसर्ग प्रसरास्पदं तदानीं तस्य परमं वक्त्रं तत्र शैवी मुखमिहोच्यते इति यत् शास्त्रेषु प्रोक्तं ततः तस्य परमं वक्त्रम् आविर्भवति। कीदृशं विसर्ग प्रसरास्पदं विसर्गः सृष्टिः तस्य प्रसरः अनुत्तर विकासोद्यत जगदानंद सुंदरम कीदृशं तत् परमं वक्त्रम् अनुत्तर विकासोद्यत अनुत्तरस्य उत्तरस्याप्यनुत्तरम् इति षोडशविधा अर्थाः तत्र प्रोक्तं परात्रिशिका विवृत्ति इत्यस्मिन् भावी वक्त्रा विभागेन बीजं सर्वस्य यत्सितं भावी वक्त्र विभागेन तस्मिन् सर्वस्य बीजं यथा न्यग्रोध बीजस्था इत्यादिवत् यत् पुरा सूचितं तादृशं बीजं तस्मिन् स्थितं हृत्स्पन्द परासार निर्नामि ऊर्म्यादितन्मतम् एतत्परं त्रिकं पूर्वं सर्वशक्ति अविभागवत्। अस्मिन् किञ्चित् पाठभेदः वर्तते। हृत्स्पन्द दृक् परासार निर्नामि हृत्स्पन्दः हृदयस्य हृदयं भवति ये पराबीजः यस्मिन् सर्वं बीजरूपेण स्थितं तस्य स्पन्दः बहिरुन्मेषः तत्परायाः सार निर्नामि ऊर्मादितन्मतम् एतत्परं त्रिकं पूर्वं सर्वशक्य विभागवत्। अत्र भाव समुल्लास शंका संकोच विच्युतिः स्वानंद लीनता मात्रा इच्छा कर्म दृक्तयम् कर्म दृक् इच्छा कर्म दृक् माने ज्ञानेच्छा क्रिया इति एते ये भाव समुल्लास शंका संकोचात् विनिर्मुक्तः भावस्य यः समुल्लासः तस्य तस्मिन् शंकारूपी यत् संकोचः वर्तते तस्य विच्युतिः यत्र भवति तस्मिन् स्वानन्दलीनता मात्र स्वानन्दे लीनता मात्र स केवलं ज्ञानेच्छा क्रिया दृक् मात्रं तत् मात्रतया स्व अवतिष्ठते। तथा च गुरवः शैव दृष्टा वित्थं न्यरूपयन् शिवदृष्टि इत्यादिषु शिवदृष्टि इत्यस्मिन् एवमेव गुरवः नाम सोमानन्दनाथः एवमेव एनं निरूपितवान् शिवैक्याख्यातिरूप भ्रान्तिमय संसारावस्था यावन्नोन्मिषति तावदपि तावत्येव उक्तरूप शिवता तथा च शक्तिपञ्चकम् अपि तदानीमेकरूपम् अपि व्यवहारापेक्षया कार्यसम्भवाद् अस्त्येव तथा हि परापरावस्थायां योऽहम् इति सहज प्रत्यवमर्शात्मा प्रकाशः स एव परानपेक्षः पूर्णत्वादानन्दरूपो निर्वृत्तचिन्मयः स्थित एव सैव स्वतन्त्रता मुख्या शिवता तदुक्तं चिदाहलाद इति। अच्छा, पूर्णचिदानंद मात्रे अनुभवः प्रकाशनं न तु बाह्ये। तथैव तत्रैव लयो यस्य स तथा अनेन निवृत्त चित् कथिता इच्छा ज्ञान क्रियास्तु भिन्न विषयादपेक्षया स्फुटी भवन्ति। परावस्थायां पुनः योऽहम् इत्येव स्वभावः प्रकाशते तावत् प्रकाशत्वात् तदेव ज्ञानं संरम्भरूपत्वात् सैव क्रिया तत्स्वभावत्वेन
तदभ्युपगमात् इच्छापि स्थिता एव इत्याह तदिच्छा तावती इति तावच्च स्वरूपं क्रिया इति योज्यं। पुरा ज्ञानेच्छा दृक् इत्यादीनाम् एकैकं कृत्वा अत्र विस्तारः क्रियते अथवा तावद् ज्ञानम् इति तावत् शब्दः क्रियायां स्त्रीलिङ्गः परिणमनीयः द्वितीयस्त्वन्ते तावत् शब्दः क्रमार्थः परापरादि अवस्था अपेक्षा अतएव भिन्न विषया भावेपि अभ्युपगम प्रकाश संरम्भाणां सर्वदा प्रकाशमयत्वेन अविचलनाद इच्छादि व्यवहार योग्यता एव इत्युक्तं सुसूक्ष्मा इति सुसूक्ष्मत्वं ईशितव्याद्यभावेन सुसूक्ष्मत्वं कथम् ईशितव्याद् ईशु प्रेरणायां तो अन्यत्र कश्चित् प्रेरकभावः तत्र नास्ति स्वयं स्वात्मानं इति। तो ईशितव्यादि अभावेन ईशितव्यादि अभावेन विभाग अपरिकल्पनात् अतएव शक्तिसामरस्यं पूर्णचिन्मात्र प्रकाशतात्मत्वात् चिदाह्लादपरत्वं च उक्तम्। सैव च निर्विभागता परावस्था यदैवमास्ते परस्तदा इत्युक्ता इति शिवदृष्टि इत्यस्य व्याख्याने स यदास्ते चिदाह्लाद मात्रानुभव तल्लयः। शिवदृष्टि इत्यस्मिन् शिवदृष्टि ग्रन्थे अस्य उत्पलदेवस्य टीकायां ततः उदाहृतं। तदिच्छा तावती ज्ञानं तावत् क्रिया हि सा सुसूक्ष्मशक्तित्रितय सामरस्येन वर्तते। यावत् इच्छा तावत् ज्ञानं तावत् क्रिया अर्थात त्रिसृषु ज्ञानेच्छा क्रियादिषु समान एकरस्यत्वं सुसूक्ष्मशक्तित्रितय सामरस्येन वर्तते। यदानीम् इच्छा ज्ञान क्रिया इति समानतया अवस्थिता तदानीं शक्तित्रितये सामरस्यं भवति। चिदरूपाह्लादपरमः सदा भिन्नो भवेदिति ननु चेदृशी विश्वात्मभूते संकोचवर्जनात् विकल्पकल्पनामूला कथं शास्त्रादिसम्पदः उच्यते सर्व एवायं बोधः संवित् प्रभामयः। तो एवं चिद्रूपाह्लाद परमः तदा अभिन्नः चिद्रूप आह्लाद परमाह्लादः भवति। तदानीं यदानीं ज्ञानेच्छा क्रिया इति त्रिसॄणां सामरस्येन अवस्थितिर्भवति। अत्र शंका भवति ननु चेदीदृशी विश्वात्मभूते संकोचवर्जनात् विश्वात्मभूते संकोचाभावात् यदि ईदृशी विकल्पकलनाभूतः विकल्प तो ईदृशी स्थितिः चेदृशी ननु च ईदृशी विश्वात्मभूते संकोच कल्पनात् वर्जनात् एवं स्यात् तो विकल्प कल्पना मूलाः शास्त्रादि संपदः कथम्। ततः शास्त्रेषु विकल्प कल्पना एव शास्त्रस्य शब्दजालस्य हेतुः भवति। तो तस्मिन् चिदाह्लादे परमे चिद्रूपे चिदाह्लादे अभेदभावेन अवस्थिते तत्कथं संभवति। उच्यते सर्व एवायं बोधः संवित् प्रभामयः प्रकाशरूपतायोगात् चिदामर्श घनात्मकः तदामर्श स्वभावोऽयं यः प्रकाशः प्रकाशते स एव किन्न शास्त्रौघः किमन्यैर्युक्तिडम्बरैः परवाग् देवता विद्धस्तत्रासौ केवलं भवेत्। प्रकाशरूपतायाः संयोगात् चिदामर्श घनात्मकः यः अमर्श विमर्श स्वभावोऽयं यः प्रकाशः वर्तते स एव किं न शास्त्रौघः किमन्यैर्युक्तिडम्बरैः परवाग् देवता विद्धस्तत्रासौ केवलं भवेत् न तु लौकिकमायीय वर्णपुञ्ज विचित्रितः। तो स एव किन्न शास्त्रौघः स एव प्रकाशः शास्त्रौघः किमन्यैर्युक्तिडम्बरैः अन्ययुक्ति इत्यादिभिः यत् युक्ति आडम्बरेण किं स एव किं न शास्त्रौघः परवाग्देवता विद्धस्तत्रासौ केवलं भवेत्। तत्र केवलं परदेवता विद्धः
तत्र सो प्रकाशात्मा केवलम् अर्थात् एकः सद्वितीयवर्ज्यः केवलं भवेत्, न तु लौकिकमाय्यीय वर्णपुञ्जविचित्रता। लौकिकशास्त्रेषु वर्णादि व्याख्यानं भवति, लौकिकं माय्यीयवर्णपुञ्जविचित्रिताः, तत्र तादृशं शास्त्रं न भवति। अत्र वृत्तिः चिदात्मनश्च ईश्वरस्य आत्मनि इव अभेदेन अर्थेष्वपि प्रकाशो अस्ति, अन्यथा प्रतिभासमानार्थैकविषयो निर्मातृतामयो विमर्श इच्छारूपो न स्यात्। ये प्रत्यभिज्ञा हृदय प्रथमे अध्याये 10वें श्लोके उक्तं श्री प्रत्यभिज्ञायाम् आत्मसंस्थस्य भासनम् न तो लौकिकं माय्यीय वर्णपुञ्ज विचित्रितः अस्त्येव न विना यस्माद् इच्छामर्षः प्रवर्तते स्वभावम् अवभासस्य विमर्शं विदुरन्यथा। यस्य विना अस्त्येव न विना तस्मात् इच्छामर्षः प्रवर्तते, तस्य बिना इच्छामर्षः विमर्शः न प्रवर्तते, स्वभावम् अवभासस्य विमर्शं विदुरन्यथा। अन्यथा अवभासस्य स्वभावम् एव विमर्शः इति कथ्यते, ज्ञायते। प्रकाशोऽर्थो परक्तो तुल्यो रत्नादिकैः इति अतवृत्तिः प्रकाशो अर्थोपरक्तोऽपि तुल्यो रत्नादिकैः प्रकाशस्य मुख्य आत्मा प्रत्यवमर्षः तम बिनार्थभेदिताकार परस्य अस्य स्वच्छता मात्रं न तु अजाड्यं चमत्कृतेरभावात्। प्रकाशस्य मुख्यः आत्मा प्रत्यवमर्षः बिना अर्थभेदिता आकार अस्य आकारस्य अर्धभेदितां विना स्वच्छता मात्रं न तु अजाड्यं चमत्कृतेरभावात्। स्वच्छता मात्रं न तु अजाड्यं चैतन्यं न भवति चमत्कृतेरभावात्। चमत्कृतिः विश्रान्तिः। किंच यत् किंच नामात्र चित् चमत्कार गोचरः न तु जाड्यं चमत्कारेरभावात्। किंच यत् किंच, ये अस्य पूर्वार्धः मन्ये अस्मिन्नेव आगतः। किंच यत् किंच नामात्र चित् चमत्कार गोचरः। ह्लादनामादि विषयस्तदासौ भवति स्फुटः तद्विमर्शान्तरालम्ब समुच्छलन योगतः पश्चात् सुस्फुटतामेति तथा च गुरुरुचिवान्। तेषां गुरुभिः किं मुक्तं यत् यत्किञ्चित् नामत्र चित् चमत्कार गोचर यत्किमपि विद्यते ह्लादनामादि विषयः तदासौ भवति स्फुटः। तस्यैव चित् चमत्कार गोचर यत्किमपि विद्यते तस्य ह्लादः इति नाम भवति। जी। तद्विमर्श अंतरालाम्ब समुच्छलन योगतः पश्चात् स्फुटतामीति तथा च गुरुरुचिवान्। तस्य विमर्शस्य अंतरालंबस्य यदानीम् अंतरालम् आलम्ब्य समुच्छलनं यदानीं प्रयुज्यते तस्य समुच्छलनं भवति। तदनन्तरं सप्रकाशः यद्वा ह्लादः चित्चमत्कार गोचर यत्किमपि भवति स ह्लादः स्फुटतामीति स्पष्टतया प्रतिभाति। तथा च गुरुवान् यथा सुसंविदा सिद्धं सुखादि व्यवतिष्ठते। यथा तत्र स्फुटतामेति स्फुटता तस्य किं फलं यथा स्वसंविदा सिद्धं सुखादि व्यवतिष्ठते न हि व्यवस्था समये वेद्यते तथा वश्योपगन्तव्यः स्वसंविद साधनादिति। तो
तो यदानीं समापत्तिः भवति व्यवस्थासमये स्वसंविदा तदानीं न वेद्यते एव तथा जी अवश्योपगन्तव्यः स्वसंवित् साधनादिति। तो स्वसंवित् साधनात् सः प्रकाशात्मा यद्वा चित् यत्किं चित् चमत्कारगोचरः मुख्य आत्मा अवश्यमेव अवगन्तव्यः। एवमत्रापि पश्चात् यद् ज्ञानाद् उल्लासवर्तमनि सर्वाभेदमयी भूमिः यावत्तामृश्यतां व्रजेत् तावत्तद् उचितोदार विमर्शांशस्फुटत्वतः तादृक् स एव शास्त्रत्वं प्राग्विसर्गः प्रपद्यते। तो पुरायत शास्त्रस्य शास्त्रमूलकत्वं कथं किं नाम शास्त्रत्वम् और एवं ये स्वसंविदाकारतया अवस्थितस्य प्रकाशस्य प्रकाशात् शास्त्रविकल्पना कथम् उदैति इति आदौ किं नाम शास्त्रत्वम् इति परिभाषितम् एतावत्। जी तावदुचितोदार विमर्शांशस्फुटत्वतः तादृक् स एव शास्त्रत्वं प्राग्विसर्गः प्रपद्यते। एतदेव तु युक्तं स्यात् तथा ह्यनुपधौ परे शास्त्रार्थेऽपि समाचार लेशः कोऽपि विभाव्यते। सनूनं स्फुटता धाम अभिज्ञानादिशक्तिमान् वैचित्य अपरिबृंहिता तद्वैचित्य परिबृंहिताः यथा मुखस्य तद्व्यक्ति स्थाने सुमुखरेपणौ खड्गे चंचल सद्वृत्त सूक्ष्म दीर्घादिका स्थितिः तदित्थं परमे रूपे प्रोद्भूता ज्ञान संपदः अनवच्छिन्न हृदय बीजात्मत्रय संसुंदराः यदा तु छलदाकारः स्वतरंगांतरात्मनाम् आत्मकां विशिसृक्षति भावोघान् भैरवः शक्तिब्रह्मितः तदा ता एव विज्ञान उपाधिजान् ईशत् क्रिया समाचार यंत्रणां संस्थिता इव एतावता परितस्तत्तरंगौघ तात्मतां समुपाश्रिते तथापि जगदानंद सुंदरे बोधभैरवे भाव निर्भरता मात्र संतृप्ते शक्तिशालिनी पूर्णया तेजशक्त्यैव न्यक्यते शक्ति संपदे तादृगे विमर्शात्मा ज्ञानधारा विजृंभते यस्यां भोगोपदेशेन कोऽपि लादः प्रवर्तते। शोभनम्। जी जी स्वामीचरण। अन्ये न आगच्छन्ति। अन्य न आगता को केपि। विजयिनं मालिनी विजय वार्तिकं पृथक्कृत्य जी आप्यतां यतो हि श्वः अध्ययने जी जी स्वामीचरण। ओम नमो अहमर्धाय लोकानां सिद्धेतवे सच्चिदानंद रूपाय शिवाय परमात्मने। नारायण। प्रणम्यन्ते स्वामीचरण। धन्यवाद। नमो नमः।